श्री आदित्यकवचस्तोत्रम् अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप्छन्दः आदित्यो देवता श्रीं बीजं नीं शक्तिः सूं कीलकं ममादित्यप्रसादसिद्ध्यत्यध्ये जपे विनियोगः ध्यानम्

स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातुः हृदयं पातु, पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सकिस्तिनी ऊरू पातु सुरश्रेष्ठो जानूनी पातु भास्करः जङ्घे मे पातु पार्ताण्डो गुल्पौ पातु द्विषां पतिः

सकुङ्कुमाभं सकुशं सपुष्पं च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद इति आदित्यकवचं समाप्तम्